ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगेन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादम् शङ्करं लोकशङ्करम्। अपारकरुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारम् प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। पञ्चदश्याः तृतीय अध्यायस्य अध्ययनम् अद्य करणीयं, किन्तु अग्रिममासान्ते इत्युक्ते डिसेम्बर् मास अन्ते पञ्चदशीम् अनुसरामः। चिन्तनं कृतवान् यत् अस्माकं प्रति वारद्वयम् एव अस्ति। 7 दिनाङ्क आरभ्य
द्वाविंशतिदिनाङ्कपर्यन्तम् आनेकट्टि आनेकट्टि तत्र क्याम्प् अस्ति, तत्र तत्र एव भवामि। अतः वारद्वये किञ्चित् लघु प्रकरणं पश्यामः इति चिन्तितवान्। अतः नूतन अध्यायस्य आरम्भः, पञ्चदशी अध्यायस्य आरम्भः अनन्तरं कुर्मः। यद्यपि आरब्धवन्तः तथापि अग्रिममासान्ते पञ्चदश्याम् अनुसरणं कुर्मः। चिन्तयामि अद्य अग्रिमसप्ताहे अपि, नेक्स्ट् वीक् आल्सो, लघुतमप्रकरणग्रन्थं पश्यामः इति। अत एव एकश्लोकी नाम प्रकरणग्रन्थस्य अध्ययनं कर्तुं शक्यते इति मया चिन्तितम् अभवत्। एकश्लोकी नाम लघुतमप्रकरणग्रन्थः अस्ति। तदपि प्रकरणग्रन्थः लघुतम इत्युक्ते अस्मिन् प्रकरणग्रन्थे एकः एव श्लोकः अस्ति। यद्यपि एकः एव श्लोकः, तथापि प्रकरणग्रन्थः एव। वेदान्त विषय प्रतिपादनम् एव अन्यग्रन्थैः इव एषः ग्रन्थः अपि क्रियते। अस्य ग्रन्थस्य अध्ययनात् पूर्वं किञ्चित् वेदान्तविषये परिचयं प्राप्य अनन्तरं ग्रन्थ प्रवेशनं कुर्मः। यद्यपि अस्माकं परिचयं न आवश्यकं, वेदान्त परिचयं न आवश्यकं, तथापि किञ्चित् परिचयं प्राप्नुमः। प्राप्य अनन्तरं ग्रन्थ प्रवेशनं कुर्मः। किमर्थम् इति पृच्छेत्, ग्रन्थ अध्ययन पूरणार्थम्। अतः किञ्चित् परिचयं प्राप्त्वा ग्रन्थप्रवेशनं कुर्मः इति चिन्तयामि। प्रथमतः वयं जानीमः, सर्वेषां जन्तूनां मध्ये मनुष्य जन्म अतीव दुर्लभम् इति। अतः एव लोके मनुष्य जन्मनः प्रशंसां क्रियते सर्वैः। विवेकचूडामण्यामपि आचार्येण उक्तं, भगवत्पादेन पादैः उक्तम्, आरम्भे एव उक्तं, जन्तूनां नरजन्म दुर्लभम् इति। यद्यपि लोके बहवः प्राणिनः सन्ति, तथापि नरजन्म दुर्लभम् इति। लोके मनुष्याः अन्यप्राणिनः च जीवन्ति। अन्यप्राणिनः इत्युक्ते अमनुष्याः, न मनुष्याः, अमनुष्याः इत्युक्ते पशुपक्ष्यादयः। अतः मनुष्याः अमनुष्याः लोके जीवन्ति। मनुष्यानां मध्ये, तयोः मध्ये कः मुख्यभेदः अस्ति? अन्यजन्तुभ्यः कथं मनुष्यः विशिष्यते? किमर्थं मनुष्यस्य प्रशंसां क्रियते शास्त्रैः, सर्वैः शास्त्रैः? तदर्थं एकं प्रसिद्ध सुभाषितम् अस्ति। प्रसिद्धसुभाषितेन तत् स्पष्टीकृतं भवति। आहार निद्रा भयमैथुनं च
सामान्यमेतत् पशुभिर्नराणां बुद्धिर्हि तेषाम् अधिको विशेषः बुद्ध्या विहीनाः पशुभिः समानाः इति। एतत् सुभाषितं वयं सम्यक् जानीमः। अस्य सुभाषितस्य अन्य पाठः अपि अस्ति, भेदः अपि अस्ति। धर्मः इति, धर्मः एव तेषां विशेषः, धर्मेण विहीनाः मनुष्याः पशुभिः समानाः इति। धर्मः भवतु अथवा बुद्धिः भवतु, बुद्धिः अस्ति चेदेव धर्मः अपि भवति। यद्यपि पशुभिः इव मनुष्याणाम् अपि भोजन व्यवहारः, सुषुप्तिः, निद्रा, त्राणम् इत्युक्ते आत्मरक्षणं, सर्वैवल्, सन्ततिः, प्रोक्रियेशन्, रिप्रोडक्षन् इति, आहार निद्रा भय मैथुनम् इति चत्वारः समानाः भवन्ति। तथापि पशुभ्यः मनुष्याणाम् एका अधिकविशेषता अस्ति। सा का इति पृच्छेत् सा बुद्धिः एव। तत्कारणात् एव मनुष्यः अन्य जन्तुभ्यः विशिष्यते। अतः एव धियो यो नः प्रचोदयात् इति प्रतिदिनं गायत्री मंत्र रूपेण सर्वैः द्विजनैः प्रार्थ्यते। धियः अस्माकं धियः प्रचोदयात्। धियः इत्युक्ते बुद्धिः, धीः बुद्धिः। बुद्धिः यदि पूर्णतया न प्रकाशते तर्हि यद्यपि रूपेण मनुष्यः भवति तथापि सः मृगः एव। मनुष्यरूपेण मृगाः चरन्ति इति भर्तृहरिणा नीतिशतके उक्तम्। यथा उक्तं भर्तृहरिणा नीतिशतके, तद्वत् लोके अपि केचित् मनुष्याः सन्ति एव, रूपेण मनुष्यः किन्तु मृगः एव। किमर्थं? बुद्धिः तेषां बुद्धिः न प्रकाशते। बहवः मनुष्याः लोके सन्ति, एतावत् सन्ति एव। बुद्धिः अस्ति, अतः धर्मः अस्ति। बुद्धिः नास्ति चेत् धर्मज्ञानं न भवति। धर्मज्ञानं कदा भवति? बुद्धिः अस्ति चेत् धर्मज्ञानं भवति। यदि कस्यचित् मनुष्यस्य धर्मः नास्ति, धर्मज्ञानं नास्ति, तर्हि सः न तु मनुष्यः, पशुः एव। धर्मं विना पशुसमानः एव। किञ्च मनुष्याणाम् इच्छायां विषये अपि स्वतन्त्र अस्ति। स्वेच्छया अन्य जन्तूनां स्वेच्छा नास्ति, किन्तु मनुष्याणाम् इच्छायां विषये स्वतन्त्रता अस्ति। अतः एव स्वेच्छया स्वस्य उत्थानं वा अथवा पतनं वा कर्तुं शक्नोति। केवलं मनुष्यैः एव शक्यते उत्थानं वा पतनं वा। अन्यजन्तुभ्यः एतावत् न कर्तुं शक्यते। किमर्थं? स्वतन्त्रता नास्ति। इच्छा विषये इच्छा नास्ति। स्वतन्त्रतया इष्टुं न शक्यते। बुद्धिः अस्ति, अतः धर्मज्ञानं, धर्मचिन्तनं, ज्ञानशक्तिः अस्ति। ज्ञानशक्तिः अस्ति, अतः इच्छाशक्तिः अपि अस्ति, क्रियाशक्तिः अपि अस्ति। त्रयः शक्तयः सन्ति: ज्ञानशक्तिः, इच्छाशक्तिः, क्रियाशक्तिः। ज्ञानम् अस्ति चेत् इच्छा अस्ति चेत् इच्छित वस्तु प्राप्त्यर्थं क्रिया भवति। अतः एव जानाति, इच्छति, करोति, अतः यतते, प्रयत्नं करोति इति क्रमः अस्ति। जानाति इत्युक्ते ज्ञानशक्तिः अस्ति, अतः एव इच्छति।
वस्तुज्ञानं विना कथं वस्तु इच्छा भवति, वस्तुं प्रति इच्छा भवति न भवति। अतः जानाति ज्ञानमस्ति, जानाति इच्छति करोति। किं करोति? क्रियाशक्तिः। वस्तुं इच्छित इष्ट वस्तुं प्राप्य प्रयत्नं करोति, यतते। यस्य इच्छा धर्मानुसारेण वर्तते सः एव संस्कृतपुरुषः इति शास्त्रैः उक्तम्। सः संस्कृतपुरुषः यस्य इच्छा, यस्य मनुष्यस्य इच्छा धर्मानुसारं भवति, तेन यः प्रार्थ्यते तस्य नाम एव पुरुषार्थः इति। पुरुषार्थः इत्युक्ते किं? पुरुषैः, पुरुषैः इत्युक्ते पुरुषः वा नारी वा, पुरुषैः, सर्व पुरुषैः अर्थ्यते प्रार्थ्यते इति पुरुषार्थः। धर्मार्थ काम मोक्ष रूपैः पुरुषार्थाः चत्वारः वर्तन्ते। वयं जानीमः पुरुषार्थाः चत्वारः पुरुषार्थाः। एतदपि वयं जानीमः, सर्वे इष्टवस्तुं प्राप्तुम् इच्छन्ति, इष्टवस्तुं प्राप्तुम् इच्छन्ति, अनिष्टं त्यक्तुं च इच्छन्ति। इष्टम् इच्छन्ति, अनिष्टं त्यक्तुम् इच्छन्ति, तदपि इच्छा एव। कीदृशा इच्छा? त्यजन, त्यक्तुम् इच्छन्ति। किम् इष्टं भवति इति पृच्छेत्, यत् सुखं भवति अथवा येन सुखं भवति, यत् सुखं भवति, यत् वस्तु, अथवा येन सुखं भवति, येन वस्तुना, येभिः वस्तुभिः सुखं भवति, तानि इष्टानि वस्तूनि भवन्ति। तत् इष्टं भवति, येन सुखं भवति अथवा येन यत् सुखं भवति तत् इष्टं भवति, सर्वैः इष्यते। यत् दुःखम् अथवा येन दुःख अनुभवं भवति तत् अनिष्टं भवति। अतः इष्टं चेत् इच्छन्ति, अनिष्टं चेत् त्यजन्ति, त्यक्तुम् इच्छन्ति। सुखं तथा सुख कारणं, सुखम् अथवा सुख कारणम् इष्टं भवति, दुःखम् अथवा दुःखमूलम् अनिष्टं भवति। अतः एव सर्वे दुःख निवारणार्थं सुख प्राप्त्यर्थं च सदा प्रवर्तते। सुख प्राप्तये प्रवृत्तिः, दुःख निवृत्तये निवृत्तिः। दुःख निवृत्तिः किमर्थं? दुःख निवृत्ति द्वारा सुख प्राप्तिः, अतः सुख प्राप्तये प्रवृत्तिः। दुःख निवृत्तये निवृत्तिः, तदपि प्रवृत्तिः एव, अतः प्रवृत्तिः। सुख लाभार्थं दुःख परिहारार्थम् एव सर्वे प्रवर्तन्ते, सर्वे मनुष्याः लोके प्रवर्तन्ते, यतन्ते, अर्थयन्ते, प्रार्थयन्ते। अतः पुरुषार्थाः। सर्वे प्राणिनः सुख प्राप्तये, आनंद प्राप्तये, दुःख निवृत्तये च प्रयत्नं कुर्वन्ति। आनन्दो ब्रह्मेति व्यजानात्, आनन्दादेव खल्विमानि भूतानि जायन्ते, आनन्दे न जातानि जीवन्ति इति श्रुतिना उक्तमस्ति तैत्तिरीय उपनिषदि। तैत्तिरीय उपनिषद, तत्र तैत्तिरीय उपनिषदि उक्तमस्ति, आनन्दः, आनन्देन, आनन्दः, आनन्दो ब्रह्म, ब्रह्म इति। अतः सुख प्राप्त्यर्थं यतन्ते। अर्थः पुरुषः, अन्य पदमस्ति अर्थः। अर्थः इत्युक्ते किम्? अर्थ्यते इति अर्थः। पुरुषार्थ पदे तत्र अर्थः, अर्थः इत्युक्ते अर्थ्यते। कैः अर्थ्यते? अर्थ्यते इत्युक्ते
तत्र कोऽपि अस्ति किल, कैः कैः केन अथवा पुरुषैः, कैः अर्त्यते पुरुषैः अर्त्यते, यैः पुरुषैः अर्त्यते सः एव पुरुषार्थः इति। येन नरेण वा अथवा नार्या वा, नरः भवतु नारी भवतु, यत् कामयते यत् प्रार्थ्यते सः पुरुषार्थः, पुरुषाणामर्थः पुरुषार्थः इति। धर्मार्थकाममोक्षाः इति पुरुषार्थः चत्वारः भवन्ति। धर्मार्थकाममोक्षाः इति पुरुषार्थचतुष्टयम्, चत्वारः चतुष्टयम्। धर्मार्थकामपुरुषार्थ धर्मार्थकामपुरुषार्थानां त्रिविध पुरुषार्थानां समूहः, तेषां समूहः, तेषां नाम प्रेयः इति। प्रेयः मोक्षपुरुषार्थस्य श्रेयः इति कठोपनिषदि उक्तम् अस्ति। प्रेयः इत्युक्ते धर्मार्थकाम पुरुषार्थः, प्रेयः श्रेयः इत्युक्ते मोक्षपुरुषार्थः। श्रेयः श्रेयश्च प्रेयश्च मनुष्यमेतः तौ सम्परीत्य विविनक्ति धीरः इति। धीरः श्रेयः इच्छति, अन्ये जनाः प्रेयः धर्मार्थ काम पुरुषार्थान् इच्छन्ति, अतः यतन्ते। यत् सुखं पुरुषैः पुरुषार्थैः वाञ्छ्यते तत् द्विप्रकारं भवति। तत् द्विप्रकारं। यत् सुखं पुरुषैः पुरुषार्थैः सुखमेव वाञ्छ्यते, तत् सुखं द्विप्रकारं भवति, नित्यसुखम् अनित्यसुखं च इति। सुखं द्विप्रकारं भवति। सुखं भवति पुरुषार्थैः, किन्तु तत्र भेदः अस्ति, नित्यसुखम् अनित्यसुखम् इति। अनित्यसुखम् इत्युक्ते विषयसुखं, कामः इत्यर्थः। विषयकामः, विषयकामः तु इन्द्रियजन्यम्, इन्द्रियजन्य विषयकामः एव अनित्यसुखम्। तत्र कोऽपि दोषः नास्ति, तत्तु धर्मानुसारेण भवितव्यं। सुखं यत् सुखम् इन्द्रियैः जायते तत् धर्मानुसारेण भवितव्यम् इति एव शास्त्रैः उक्तमस्ति। धर्म अविरुद्धः कामः अहमेव इति भगवता गीतायाम् उक्तम्। अतः धर्म अविरुद्ध कामः धर्मानुसारं, कामः धर्मानुसारं भवितव्यम्। अतः यद्यपि सुखम् अनित्यम् अस्ति, तथापि धर्मानुसारेण भवति चेत् भवति तर्हि कोऽपि दोषः नास्ति। अथवा एतावद् वक्तुं शक्यते, सुखस्य कारणं भवति धर्मः। धर्मः इत्युक्ते धर्मस्य अन्य अर्थः अपि अस्ति। बहवः अर्थाः सन्ति धर्मपदस्य। धर्मः इत्युक्ते पुण्यं, पुण्यमिति अन्य अर्थः अस्ति धर्मपदस्य। धर्मस्य इत्युक्ते पुण्यस्य, पुण्यलाभसाधनं भवति धर्मः, पुण्यलाभसाधनम्। अतः सुखस्य कारणं धर्मः। अतः धर्मार्थेभ्यः धर्मः अस्ति, अर्थः अस्ति। धर्मः इति पुण्यम्, अर्थः इत्युक्ते येन सुख लाभं भवति तत् अर्थः, अथवा आत्मरक्षणम् अर्थः। अतः धर्म अर्थ काम इति त्रिविध परिचिन्न पुरुषार्थाः इति, अथवा प्रेयः इति। तेभ्यः विलक्षणः भवति मोक्षपुरुषार्थः। मोक्षः अपि पुरुषार्थः, किन्तु धर्मार्थकाम इति
त्रिविध त्रिविध पुरुषार्थेभ्यः विलक्षणः मोक्षपुरुषार्थः सः एव परमपुरुषः परम पुरुषार्थः इति कथ्यते शास्त्रैः। एते धर्मार्थकामाः त्रिविधपुरुषार्थाः कीदृशाः पुरुषार्थाः इति चेत् अनित्याः। तेन अनित्यसुखं तेन अनित्यसुखं भवति। पुरुषार्थैः किं प्रार्थ्यते? आनन्दमेव। तत् अनित्यं भवति, अनित्याः भवन्ति। त्रिविधपुरुषार्थाः अनित्याः। कथं भवान् वदति एतावत् इति पृच्छेत्। अहं न वदामि, श्रुतिः एव वदति। श्रुतिः एव वदति। कुत्र? तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते। अत्र अस्मिन् लोके कर्मचितः लोकः, भूलोकः क्षीयते एव, न तु शाश्वतं क्षीयते। तद्वत् अमुत्र लोकः, यः लोकः प्राप्यते कथं? पुण्येन। अतः यः पुण्यचितः लोकः, अमुत्र लोकः तदपि क्षीयते। यथा इह लोकः क्षीयते तथा पुण्यचितः लोकः, स्वर्गलोकः क्षीयते एव। भगवद्गीतायामपि भगवता उक्तम्, एतं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये यदा पुण्यस्य क्षीणं भवति मर्त्यलोकं विशन्ति इति। अतः एव अनित्याः इति। एतत्तु युक्त्या अपि अवगन्तुं शक्यते। यत् कृतं यत् कृतं यत् क्रियते यत् कृतं तत् अनित्यं। कथं? कृतत्वात्। घटादिवत् घटः कृतः, घटः कृतः कृतत्वात्, कार्यत्वात्, मृत् कार्यत्वात् घटः अनित्यः, अनित्य पदार्थः। यथा घटः क्रियते तद्वत् सुख साधनैः, इत्युक्ते धर्मार्थ काम पुरुषैः पुरुषार्थैः सुख अनुभवमपि क्रियते एव। सुखमपि क्रियते एव, सुख अनुभवमपि क्रियते एव। अतः एव क्रियमाणत्वात्, उत्पद्यमानत्वात्, कृतत्वात् अनित्यमेव भवति। अनित्यम् इत्युक्ते तत् आगमापायि भवति। आगमापायि। मात्रा स्पर्शेतु मात्रा स्पर्शास्तु यथा गीतायां भगवता उक्तं, सुखं तु मात्रा स्पर्शाः तत्तु आगमापायिनः, तत्तु शाश्वतः आगमापायि भवति। अनित्यसुखम् आगमापायि, अनित्यत्वात् अनित्यं, न तु नित्यं। दुःखमपि न नित्यं, सुखमपि न नित्यम्। अतः एव कृतत्वात्, कार्यत्वात्, क्रियमाणत्वात्, उत्पद्यमानत्वात् यत् सुखं भवति, यत् सुखानुभवं क्रियते, सुख अनुभवं क्रियते, अथवा यत् वस्तु सुखं ददाति तत् सर्वदा न सुखं ददाति। तेन यत् सुखं लभते तत् आगमापायि भवति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनः अनित्याः इति। अतः एव अनित्याः इति। यत् सुखम् आगमापायि तस्य विनाशः भवति, विनाशः। अतः तत् अनित्यं भवति। किन्तु यत् सुखं स्वाभाविकं भवति, स्वाभाविकसुखं, तस्य केनापि परिवर्तुं न शक्यते। यत् सुखं स्वाभाविकं भवति, अतः एव तत् नित्यसुखम्। नित्यसुखत्वात्, यत् नित्यसुखं तत् नित्यसुखत्वात् विषयैः न प्राप्यते। विषयैः न प्राप्यते, विषयैः न प्राप्यते।
विषयैः न प्राप्यते वा इति पृच्छेत्। विषयैः न प्राप्यते एव, किन्तु विषयैः प्राप्यते वा न प्राप्यते वा इति पृच्छेत्। न प्राप्यते। कथं वक्तुं शक्यते? तत्तु अविषयः, तत्तु अविषयः, न तु विषयः, स्वाभाविकः, स्वाभाविकत्वात् अविषयः। यत् अनित्यसुखं तत् विषयं विना लभ्यते। यत् अनित्यसुखं तत् विषयं विना लभ्यते, किन्तु यत् स्वाभाविकं तत् स्वतः सिद्धं, तत् स्वतः सिद्धं भवति, स्वरूपत्वात् स्वतन्त्रः भवति, स्वरूपत्वात् स्वतन्त्रः भवति। यत् सुखम् आगन्तुकं भवति तत् परतः सिद्धं, पराधीनत्वात् परतन्त्रः भवति, पराधीनत्वात् परतन्त्रः। यथा उष्णजलस्य उष्णमस्ति, उष्णजलस्य जलस्य न तु उष्णमस्ति, उष्णजलस्य उष्णमस्ति, पराधीनत्वात् उष्णम् आगन्तुकं भवति, असतन्त्रः भवति। यथा भवति तद्वत् पराधीनत्वात् परतन्त्रः, स्वरूपत्वात् स्वतन्त्रः। अनित्य सुखम, अनित्य सुखम यैः पुरुषार्थैः लभ्यते तत् तत् परतन्त्रत्वात्, पराधीनत्वात्, आगन्तुकत्वात् अनित्यम्, अनित्यमिति। यत् सुखं नित्यं भवति, यत् सुखं नित्यं भवति तत् नित्यसुखं भवति, स्वरूपं सुखं भवति। इत्युक्ते आत्मानन्दः भवति। तत्सुखं स्वरूपः इत्युक्ते आत्मानन्दः। यत् सुखम् अनित्यं भवति तत् अनित्यसुखं विषयजन्यत्वात् विषयानन्दः, विषयानन्दः। सुखम् अनात्मविषयेभ्यः जायते, अतः विषयानन्दः। अतः आत्मानन्दः विषयानन्दः इति द्विप्रकारं भवति सुखम् आनन्दम्। अतः आत्मानन्दः नित्यानन्दः, आत्मानन्दः नित्यानन्दः भवति। नित्यानन्दः इत्युक्ते न तु नित्यानन्द परमहंसः, नित्यानन्दः इत्युक्ते आत्मा, आत्मनः आनन्दः न तु आगमापायि सदा भवति। आत्मानन्दः नित्यानन्दः, विषयानन्दः अनित्यानन्दः, आगमापायि विषयानन्दः। तत्र पराधीनत्वम् अस्ति। आत्मानन्द विषये स्वतन्त्र, स्वतन्त्रत्वम् अस्ति। यद्यपि अनित्यं भवति विषयानन्दः, तथापि तत्र पश्यतु, यद्यपि अनित्यं भवति विषयानन्दः, सर्वैः प्रार्थ्यते विषयानन्दः एव, तथापि शास्त्रैः न निवार्यते, शास्त्रैः न निवार्यते। श्रुतिसम्मतः एव तत् विषयानन्दः अपि श्रुतिसम्मतः एव, किन्तु श्रुतिभिः उक्तमस्ति धर्म अविरुद्धः भवतु इति। धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ इति यथा भगवता उक्तं तद्वत् धर्म अविरुद्धः, धर्म अविरुद्ध आनंद प्राप्ति शास्त्र सम्मतः एव। धर्मः, धर्म विरुद्ध कामः अहमस्मि इति भगवतः उपदेशः, अतः एव धर्मानुसारं भवति यदि भवति आनन्दः तत्तु शास्त्रसम्मतः एव। तदर्थमेव वेदे, वेदपूर्वस्य कर्मकाण्डम् अस्ति। कर्मकाण्डद्वारा धर्मानुसारेण आनन्दप्राप्तिः, आनन्दप्राप्तिः भवति। तदपि शास्त्रैः उपदिष्टः एव भवतु। यः धर्मम् इच्छन् तत्प्रति धर्मं प्रति
तं प्राप्तुं गच्छन्ति यतन्ते अथवा यः धर्मम् इच्छन्ति सः धर्मार्थी इच्छन् तत् तं प्राप्तुं धर्मं प्राप्तुं गच्छन्ति यतन्ते प्रयत्नं करोति यः करोति प्रयत्नं करोति सः धर्मार्थी धर्मार्थी इत्युक्ते यः धर्मम् इच्छन् धर्मं प्राप्तुं पुण्यं प्राप्तुं यतते गच्छति सः धर्मार्थी यः भोगम् इच्छन् इत्युक्ते कामं कामविषयम् इच्छन् प्रवर्तते यतते सः कामार्थी धर्मार्थी कामार्थी तद्वत् यः अर्थं प्रार्थ्य तान् सम्पादयितुं यतते प्रवर्तते सः अर्थार्थी अतः धर्मार्थी कामार्थी अर्थार्थी धर्मार्थी भवतु कामार्थी भवतु अथवा अर्थार्थी भवतु कोऽपि भवतु वेदस्य पूर्वभागेन वेदस्य पूर्वभागः तेषां कृते अति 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 प्रयुक्ताः अति प्रयोजनभूताः भवन्ति तेषां कृते धर्मार्थिनां कामार्थिनाम् अर्थार्थिनां कृते बहु प्रयोजनभूताः भवन्ति वेदस्य पूर्वभागः तेभ्यः विलक्षणः पुरुषार्थः अस्ति कः किं कः कीदृशः पुरुषार्थः तत् तत् न तु लौकिकः तत् सः पुरुषार्थः एव सः एव वेदस्य अन्तिमभागे उक्तम् अस्ति अतः यः पुरुषः सम्यक् आलोचयित्वा सम्यक् चिन्तयित्वा धर्मार्थ काम पुरुषार्थाः अनित्याः इति सम्यक् ज्ञात्वा मोक्षं प्रार्थयति सः एव मोक्षार्थी धर्मेण अथवा कामेन अथवा अर्थेन किं प्रार्थ्यते पुरुषः सुखम् एव तत् सुखम् अनित्यम् एव भवति कथं धर्मः अनित्यं धर्मः इत्युक्ते पुण्यम् अनित्यं भवति अर्थः अपि अनित्यं कामः अपि अनित्यम् अतः सुखम् अपि यत् सुखं जन्यते यत् सुखं प्राप्यते तत् अनित्यं भवति किन्तु तेभ्यः पुरुषार्थेभ्यः विलक्षणः पुरुषार्थः मोक्षपुरुषार्थः यः मोक्षं प्रार्थयति किमर्थं मोक्षं प्रार्थयति तेन नित्यसुखं लभ्यते अतः सः एव मोक्षपुरुषार्थी सः एव मोक्षं पुरुषार्थी मोक्षम् इच्छन्ति मोक्षम् इच्छन् यतते अतः मोक्षार्थी इति मोक्षार्थी अतः मोक्षार्थी अत्र प्रश्नः उदेति यत् प्राप्तये पुरुषार्थप्राप्तये साधनानि आवश्यकानि कथं पुरुषार्थसाधनज्ञानं लभ्यते इति पुरुषार्थसिद्धिः साधनं विना न भवति कथं साधनज्ञानं लभ्यते पुरुषार्थानां तथा साधनानां ज्ञानं वेदेन एव ज्ञातुं शक्यते वेदेन एव अन्य प्रमाणेन पुरुषार्थानां तथा पुरुषार्थसाधनानां ज्ञानं न भवति न लभ्यते लब्धुं न शक्यते अतः ईश्वरेण ऋषिभिः द्वारा यत् ज्ञानं प्रकटयति तस्य नाम एव वेदः इति अतः वेदस्य आवश्यकत्वं भवति वेदः इत्युक्ते न तु ग्रन्थः सर्वैः एतावत् मन्यते वेदः इत्युक्ते ग्रन्थः न तु ग्रन्थः वेदः इत्युक्ते ज्ञानं
शब्दराशि तत्तु ज्ञानं ज्ञानराशि विन्दन्ति चतुरः पुरुषार्थान् तत्प्राप्ति उपायाञ्च अनेन इति वेदः पुरुषार्थाः चत्वारः पुरुषार्थ ज्ञानं तत्प्राप्ति उपायं च येन भवति सः वेदः इति विद्यते ज्ञायते लभ्यते इति वा एभिः धर्मादि पुरुषार्थैः सः एव वेदः वेदन साधनत्वात् वेदः इति अन्य व्युत्पत्तिः अपि अस्ति वेदन साधनत्वात् इति वेदशास्त्रस्य व्युत्पत्तिः बहु प्रकारैः क्रियते वेदन ज्ञानं ज्ञानसाधनत्वात् वेदः वेदः इति अस्माभिः दृष्टं पूर्वं सायणाचार्येण उक्तवचनम् इष्टप्राप्ति अनिष्टपरिहारयोः अलौकिकम् उपायं यः ग्रन्थः बोधयति वेदयति सः वेदः इति वेदः प्रमाणं तद्विषये अपि सायणाचार्येण उक्तम् एकः श्लोकः अस्ति प्रत्यक्षेण अनुमित्या प्रत्यक्षेणानुमित्या वा यस्तूपायो न बुध्यते येनं विन्दति वेदेन तस्मात् वेदस्य वेदता वेदस्य वेदत्वं वेदता अस्ति तस्मात् वेदस्य वेदता येनं विन्दति वस्तु उपायः प्रत्यक्षेण अनुमानेन वा इति अन्य प्रमाणैः यः उपायः न बुध्यते तत्तु वेदेन एव भवति अतः वेदः प्रमाणं भवति प्रमाणत्वात् वेदः इति अतः वेदः प्रमाणः कीदृशं प्रमाणम् इति पृच्छेत् कीदृशं प्रमाणं वेदः अपौरुषेय प्रमाणम् अपौरुषेय प्रमाणं वेदः वेदस्य वेदप्रमाणस्य भागद्वयमस्ति प्रथमभागः अन्तिमभागः इति वेदेषु विभागः अस्ति अपौरुषेय प्रमाणस्य वेदस्य भागद्वयम् अस्ति वेदानाम् अवसानभागः इत्युक्ते अन्तिमभागः वेदान्तः अथवा उपनिषदः इति वेद अन्तर्भूतत्वात् वेदान्तः अपि यथा वेदः प्रमाणं भवति वेदः इत्युक्ते सम्पूर्णवेदः वेद अन्तर्भूतत्वात् उपनिषदः अपि प्रमाणम् एव न तु केवलं ज्ञानकाण्डम् प्रमाणत्वात् वेदः अतः वेद ज्ञानकाण्डमपि वेद अन्तर्भूतत्वात् उपनिषदः अपि प्रमाणम् एव प्रमाणम् इत्युक्ते प्रकर्षेण नीयते ज्ञायते अनेन इति प्रमाणं वेद पूर्वं भवतु वेदपूर्वः भवतु अथवा वेद अन्तः भवतु वेदः तु प्रमाणं वेदपूर्वेण अपि ज्ञायते ज्ञानं भवति किन्तु ज्ञात्वा अनन्तरं तत् प्राप्तुं यत्नं प्रयत्नम् आवश्यकं किन्तु वेदान्तविषये ज्ञानेन एव प्रयोजनं भवति कर्मकाण्डे अथवा पूर्वभागे ज्ञात्वा अनन्तरं तत् प्राप्त्यर्थं ज्ञात्वा न तु प्रयोजनं भवति ज्ञात्वा करणीयं प्रथमतः ज्ञानम् अनन्तरं कर्म भवति अतः एव कर्मकाण्डं कर्मणा एव पुरुषार्थसिद्धिः धर्मः भवतु अर्थः भवतु अथवा कामः भवतु पुरुषार्थसिद्धिः किन्तु ज्ञानकाण्डेन तत्र प्रयोजनं ज्ञानेन एव भवति अतः एव ज्ञानकाण्डं वेदपूर्वः वा वेद अन्तः वा ज्ञानमस्ति किन्तु यद्यपि ज्ञानं विषये ज्ञानं समानमस्ति किन्तु भेदः अस्ति ज्ञानात् अनन्तरं कर्म अस्ति
वेदपूर्वविषये वेद अन्तविषये केवलं ज्ञानमेव अतः वेदाः सम्पूर्णवेदाः प्रमाणरूपेण वर्तन्ते प्रमाणग्रन्थाः उपनिषदः अपि वेदेषु एव वर्तते अतः वेदेषु विद्यमानत्वात् उपनिषदः अपि प्रमाणम् एव इति गण्यते वेदान्तो नाम उपनिषत् प्रमाणम् इति अस्माभिः दृष्टं वेदान्तसारे वेदान्तो नाम उपनिषत् वेदान्तः अथवा उपनिषत् पर्याय शब्दः एव वेदान्तः वदतु अथवा उपनिषत् अथवा ज्ञानकाण्डं वेदान्तो नाम उपनिषत् प्रमाणम् मुण्डक उपनिषत् भाष्ये अपि शंकर भगवत्पादैः उक्तमस्ति अस्माभिः दृष्टं पूर्वं ये इमां ब्रह्म विद्याम् उपयन्ति आत्मभावेन श्रद्धा भक्ति पुरस्सराः सन्तः तेषां गर्भ जन्म जरा रोगादि अनर्थपूगं निशातयति परं वा ब्रह्म गमयति अविद्यादि संसार कारणं च अत्यन्तम् अवसादयति विनाशयति इति उपनिषत् उपनिषत् इति पदस्य अर्थः भगवत्पादैः उक्तमस्ति मुण्डकोपनिषदि भाष्ये तत्र अस्ति शदृ धातुः विशरणगति अवसादनेषु अर्थेषु शदृ धातोः प्रयोगः भवति जन्म गर्भजन्म जरा रोगादि अनर्थपूगं निशातयति अथवा परं ब्रह्म वा गमयति गत्यर्थः गत्यर्थे अपि शदृ धातुः प्रयुज्यते अथवा अविद्यादि संसार कारणम् अत्यन्तम् अवसादयति विनाशयति अतः एव उपनिषद् इति नाम इत्युक्ते ज्ञानेन एव प्रयोजनं किं प्रयोजनं गर्भजन्म जरा रोगादि अनर्थपूगं निशातयति अविद्यादि संसार कारणम् अत्यन्तम् अवसादयति इत्युक्ते मोक्षः ज्ञानेन एव मोक्षः ज्ञानेनैव प्रयोजनम् अस्ति किं प्रयोजनं मोक्षप्राप्तिः उपनिपूर्वस्य तदेह एव एवम् अर्थस्मरणात् इति भाष्यकारैः तत्र उक्तमस्ति उपनिषद् शब्दस्य निरुक्तिः एतावत् भाष्यकारेण कृता अस्ति मुण्डक उपनिषदि प्रमाणग्रन्थत्वात् उपनिषदं विना ज्ञानप्राप्तिः मोक्षः च न सिद्ध्यति इति सम्यक् सिद्धं भवति सुसिद्धं भवति प्रमाणग्रन्थत्वात् उपनिषदं विना कथं ज्ञानप्राप्तिः भवति ज्ञानं विना कथं मोक्षः अतः उपनिषदा एव उपनिषत् अध्ययनेन एव ज्ञानेन एव मोक्षसिद्धिः भवति मोक्षप्राप्तिः इति सिद्धम् अतः अस्मिन् मोक्षप्राप्तिः तु वेदान्तविषयः अतः वेदान्तविषये अस्मिन् वेदान्तविषये बहवः ग्रन्थाः वर्तन्ते वयं जानीमः एव यत् वेदान्तस्य प्रस्थानत्रयम् अङ्गीक्रियते प्रस्थानत्रयम् इत्युक्ते ये ग्रन्थाः त्रयः ग्रन्थाः जीवब्रह्म ऐक्यप्रतिपादने जीवब्रह्म ऐक्यं जीव ईश्वर ऐक्यप्रतिपादने आधारभूताः ग्रन्थाः भवन्ति भूतरूपेण ये ग्रन्थाः त्रयः ग्रन्थाः वर्तन्ते ते एव प्रस्थानत्रयमिति नाम्ना प्रसिद्धाः भवन्ति प्रकर्षेण स्थीयते प्रस्थानत्रयं त्रयः ग्रन्थाः वर्तन्ते रूपैः किमर्थं जीव ईश्वर प्रतिपादने श्रुतिप्रस्थानरूपे वर्तन्ते उपनिषदः मंत्ररूपेण वर्तन्ते उपनिषदः ऋषिभिः ईश्वरतः या विद्या प्राप्ता रूपेण रूपैः सा एव श्रुतिः इति कथ्यते श्रूयते इति श्रुतिः
ईश्वरेण उपदिष्टा तदेव श्रुतम् तदेव ईश्वरेण उपदिष्टा तदेव ऋषिभिः श्रुतम् अतः एव श्रुतिः इति ऋषिभिः श्रुताः ताः वेदाः वेदाः ऋषिभिः श्रुताः कदा कदा ऋषिभिः श्रुताः वेदाः तेषां ध्यान अवस्थायां ऋषिभिः वेदाः ईश्वरेण उपदिष्टाः वेदाः श्रुताः अतः एव ऋषयः मंत्र द्रष्टारः न तु कर्तारः मंत्राः न कृताः किन्तु मंत्राः दृष्टाः एव अतः एव मंत्र द्रष्टारः ऋषयः तैः न कृताः ईश्वरेण प्राप्ताः अतः वेदेषु उपनिषदाः सन्ति चतुर्वेदेषु कति उपनिषदः बह्वयः उपनिषदाः सन्ति उपनिषद श्रीलिंग शब्दः उपनिषद तत्रापि तत्र यद्यपि बह्वयः उपनिषदाः सन्ति तत्रापि 10 उपनिषदः प्रसिद्धाः भवन्ति कस्मात् कारणात् यतः श्रीमद्भगवत्पाद भगवत्पादाचार्यैः तेषां भाष्यं कृतम् अतः एव 10 उपनिषदः प्रसिद्धाः 10 उपनिषदः प्रसिद्धाः भवन्ति अतः श्रुति प्रस्थानं प्रस्थानत्रये प्रथमप्रस्थानं भवति श्रुतिः द्वितीयप्रस्थानम् अस्ति स्मृतिरूपेण स्मृतिप्रस्थानरूपेण भगवता कृष्णेन प्रकटिता गीता अस्ति कृष्णार्जुन संवाद रूप गीता संवादरूपेण गीता अस्ति तत्तु महाभारतस्य मध्ये स्थिता अस्ति भीष्मपर्वणि महाभारतस्य मध्ये स्थिता अस्ति व्यासाचार्येण कृतत्वात् स्मृतत्वात् महाभारते अतः महाभारतस्य मध्ये स्मृतत्वात् वेदांत उपदेशं गीतारूपेण वर्तन्ते तस्याः अपि प्रमाणरूपेण एव गण्यते प्रमाणरूपेण गण्यते गीता अपि अतः गीता स्मृतिप्रस्थानं भवति श्रुतिवत् तस्याः अपि प्रमाणत्वम् अस्ति स्मृतिप्रस्थानं स्मर्यते अतः स्मृतिः वेदांत विषयः स्मर्यते व्यासाचार्येण महाभारते अतः स्मृतिः इति गीता तु स्त्रीलिङ्गशब्दः अतः एव गीता इति शब्दः अस्ति किमर्थं गीता इति श्रीलिङ्ग गीतमेव भवितव्यं गीतमेव किन्तु श्रुतिः इति स्त्रीलिङ्गे वर्तते श्रुतिशब्दः गीतायाः अपि प्रमाणत्वम् अस्ति अतः एव गीता इति स्त्रीलिङ्गे भवति गीता इति श्रीलिङ्गे भवति यथा श्रुतिः इति श्रीलिङ्गे वर्तते तद्वत् एव अतः स्मृतिरूपेण गीता द्वितीय प्रस्थान ग्रन्थः अस्ति न्यायप्रस्थानरूपे बादरायण मुनिना व्यासाचार्येण लिखितं ब्रह्मसूत्रम् अस्ति यत् उपनिषदैः प्रतिपादितं भवति तत् सूत्ररूपे श्रुतिसम्मत तर्क अनुसारेण व्यासाचार्यैः प्रतिपादितं यत् उपनिषदैः प्रतिपादितं तदेव प्रतिपादितं व्यासाचार्यैः अपि सूत्ररूपेण अतः श्रुतिप्रस्थानं स्मृतिप्रस्थानं न्यायप्रस्थानम् इति प्रस्थानरूपेण ग्रन्थाः सन्ति एतेषां त्रयाणां समूहानां नाम एव प्रस्थानत्रयम् इति एते त्रयः ग्रन्थाः एव वेदान्तग्रन्थाः अथवा वेदांत तत्व प्रतिपादक ग्रंथाः वर्तन्ते
वेदान्ताः भवन्ति। वेदान्ताः इत्युक्ते प्रस्थानत्रयम्। किन्तु केवलं एते एव न वेदान्तग्रन्थाः। ये ग्रन्थाः उपनिषदः विषयं बोधयति, ते अपि ये ग्रन्थाः बोधयन्ति, ते अपि वेदान्ताः इति एव मन्यते। वेदान्तशास्त्रे बह्वयः प्रक्रियाः सन्ति। अनेक शब्दाः, शब्दसंज्ञकाः, शब्दसंज्ञकः, परिभाषाः वर्तन्ते। तेषां परिचयं विना शास्त्रश्रवणं कठिनं भवति। शास्त्रार्थं कथं ज्ञातुं शक्यते? शास्त्रश्रवणं कठिनं भवति तेषां ज्ञानं विना, परिभाषा ज्ञानं विना। तदर्थमेव सम्प्रदाये, अस्माकं सम्प्रदाये बहुभिः आचार्यैः शिष्यसुखबोधनार्थम् अनेकाः ग्रन्थाः रचिताः भवन्ति, लिखिताः भवन्ति। ते सर्वे प्रकरणग्रन्थाः, प्रकरणग्रन्थाः इति नाम्ना प्रसिद्धाः भवन्ति। तेषां नाम एव प्रकरणग्रन्थाः। अतः प्रकरणग्रन्थः किमिति पृच्छेत्, प्रकरणग्रन्थस्य एका परिभाषा अस्ति, तदपि अस्माकं कक्षायां बहुभिः श्रुतम् एव। शास्त्रैकदेशसम्बन्धं शास्त्रकार्यान्तरे स्थितम् आगुः प्रकरणं नाम ग्रन्थभेदं विपश्चितः इति। अतः प्रकरणग्रन्थाः बहवः सन्ति। तेषु प्रकरणग्रन्थेषु एकः ग्रन्थः एकश्लोकी। एकश्लोकी नाम एषः ग्रन्थः। अद्य वयम् एकश्लोकी नाम ग्रन्थं पठामः। एकश्लोकी इति नाम श्रुत्वा सर्वैः संस्कृतविद्यार्थिभिः ज्ञातुं शक्यते यत् अस्मिन् ग्रन्थे एकः एव श्लोकः वर्तते। एकः एव श्लोकः वर्तते। एषः ग्रन्थः अपि यद्यपि एकः एव श्लोकः, तथापि एषः ग्रन्थः अपि प्रकरणग्रन्थः एव। अन्यग्रन्थैः प्रकरणग्रन्थैः इव प्रकरणग्रन्थः एव एकश्लोकी अपि। तत्त्वबोधः अस्ति, आत्मबोधः अस्ति, विवेकचूडामणिः, दृग्दृश्यविवेकः, पञ्चदशी, अद्वैतमकरन्दः, उपदेशसारस्त्री, सर्ववेदान्तसिद्धान्तसारसङ्ग्रह, बृहत् प्रकरणग्रन्थः, वेदान्तसारः अस्ति, दशश्लोकी, शतश्लोकी, साधनपञ्चकं, निर्वाणषट्कं, मनीषापञ्चकं, मायापञ्चकम् इत्यादयः बहवः प्रकरणग्रन्थाः सन्ति। तेषु आरम्भग्रन्थः अस्ति तत्त्वबोधः। तत्त्वबोधे सर्वेषां शब्दानां परिभाषाः दत्ताः सन्ति। तात्पर्यमपि उक्तः अस्ति, किन्तु परिभाषा ज्ञानं लभ्यते तत्त्वबोधे अस्ति। अतः एव सर्वैः तत्त्वबोधस्य अध्ययनं प्रथम तत्त्वबोधः कृतः। अध्ययनं कृत्वा एव अन्य ग्रन्थ अध्ययनं कुर्वन्ति लोके। सर्ववेदान्तसारसङ्ग्रह इति प्रकरणग्रन्थे सहस्र अधिकाः श्लोकाः वर्तन्ते। अतः एव बृहत् प्रकरणग्रन्थः सर्ववेदान्तसिद्धान्तसारसङ्ग्रहः इति। यद्यपि सारसङ्ग्रहः इति उक्तमस्ति, तथापि बृहत् एव। दशश्लोकी इति प्रकरणग्रन्थे दशश्लोकाः वर्तन्ते। शतश्लोकी नाम प्रकरणग्रन्थे शतश्लोकाः। तद्वत् एकश्लोकी नाम अस्मिन् ग्रन्थे केवलम् एकः एव श्लोकः वर्तते। अतः यत् उपनिषदैः प्रतिपादितं यत् ब्रह्मतत्त्वम्, आत्मतत्त्वं, जीवब्रह्म ऐक्यतत्त्वम् उपनिषदैः प्रतिपाद्यते, तदेव सहस्रश्लोकैः वा, शतश्लोकैः वा, दशश्लोकैः वा, एकश्लोकेन वा अपि वक्तुं शक्यते। ग्रन्थे कति श्लोकाः वर्तन्ते इति श्लोकसङ्ख्यायाः मुख्य अंशं न भवति। किं मुख्य अंशं भवति? तात्पर्यं। तात्पर्यं किम्?
वस्तुप्रतिपादने वस्तुप्रतिपादने श्लोकसङ्ख्यायाः मुख्यत्वं नास्ति। श्लोकसङ्ख्याः तु भवतु 10 श्लोकाः वा 1000 श्लोकाः भवतु, 1000 श्लोकेन वा 100 श्लोकेन वा 10 श्लोकेन वा 5 श्लोकेन वा 1 श्लोकेन वा अथवा अर्धश्लोकेन वा अपि वस्तुप्रतिपादनं सम्भवति। अर्धश्लोकेन अपि सम्भवति। अर्धश्लोकेन अपि तात्पर्यम् उक्तः अस्ति एव। ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव न परः इति एकस्मिन् श्लोके प्रथम वाक्यमस्ति। ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव न परः इति अर्धश्लोकेन एव तात्पर्यम् उक्तम् अस्ति। ब्रह्मज्ञानावलीमाला इति अन्य प्रकरणग्रन्थः अस्ति, तत्र एषः श्लोकः अस्ति। ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव न परः। द्वितीयवाक्यम् अस्ति अनेन वेद्यं सच्छास्त्रम् इति वेदान्त डिण्डिमः इति उक्तमस्ति तत्र, किन्तु अर्धश्लोकेन एव तात्पर्यम् उक्तम्। अतः लोकसंज्ञा न आवश्यकं। किं श्लोकसंज्ञाः 1000 वा 10 सहस्रं वा एकं वा श्लोकसंख्यया ग्रन्थस्य महत्त्वं वक्तुं न शक्यते। तात्पर्येणेव किं कथं तात्पर्यमस्ति वा नास्ति, कथं तात्पर्यस्य प्रतिपादनं क्रियते तदेव आवश्यकम्। अतः एकश्लोकेन एव वस्तुप्रतिपादनम् एकश्लोकेन सम्भवति इति उदाहरणरूपेण एषः ग्रन्थः वर्तते, एकश्लोकी। अत्र अस्मिन् श्लोके बृहदारण्यक ज्योतिब्राह्मणस्य सारः उक्तमस्ति। बृहदारण्यके बृहदारण्यकम् इति बृहत् उपनिषत्, तत्र बृहदारण्यके 4th अध्यायस्य तृतीय ब्राह्मण रूपेण याज्ञवल्क्य जनक संवादः वर्तते। तत्र संवादः याज्ञवल्क्य जनक संवादः वर्तते। तेषां तत्त्वसारः संक्षेप रूपेण एकश्लोके एव शंकर भगवत्पादैः प्रकरण रूपेण प्रकटीकृतम् अस्ति। तस्य ब्राह्मणस्य नाम ज्योतिर्ब्राह्मणं, प्रसिद्ध ब्राह्मणम् अस्ति। ज्योतिर्ब्राह्मणस्य संक्षेपरूपः ज्योतिर्ब्राह्मणस्य संक्षेपरूपः एकश्लोकी इति एषः श्लोकः वर्तते। संक्षेपरूपेण भगवता श्लोकरूपेण उक्तम् अस्ति एकश्लोकी। अतः एकश्लोकी इति अस्य प्रकरणस्य अध्ययन आरम्भं कुर्मः। अद्य समयः नास्ति, किन्तु श्लोकं पठित्वा अद्य कक्षां समाप्य अग्रिमसप्ताहे श्लोकस्य विचारं कुर्मः। इदानीं श्लोकरटनं कुर्मः। किं ज्योतिस्तव भानुमानहनिमे रात्रौ प्रदीपादिकम्। किं ज्योतिस्तव भानुमानहनिमे रात्रौ प्रदीपादिकम्। स्यादेवं रविदीपदर्शनविधौ किं ज्योतिराख्याहि मे। स्यादेवं रविदीपदर्शनविधौ किं ज्योतिराख्याहि मे। चक्षुस्तस्य निमीलनादिसमये किं धीर्धियो दर्शने। चक्षुस्तस्य निमीलनादिसमये किं दर्शने। किं तत्राहमतो भवान् परमकं ज्योतिस्तदस्मि प्रभो। किं तत्राहमतो भवान् परमकं ज्योतिस्तदस्मि प्रभो।
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तः शान्तः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवादः गुरुजी। धन्यवादः। धन्यवाद शरणजी।